सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणि नमोऽस्तुते। अथ तृतीयोऽध्यायः। सूत उवाच शृण्वन्तु सम्प्रवक्ष्यामि पुराणानि मुनीश्वराः यदा श्रुतानि तत्त्वेन व्यासात् सत्यवतीसुतात्। मद्वयं भद्वयं चैव भद्रयं वच्चशुष्टयं नापलिङ्ग कुस्कानि पुराणानि पृथक् पृथक्। चतुर्दशसाहस्रं च मात्स्यमाद्यं प्रकीर्तितं तदाग्रहसहस्रं तु मार्कण्डेयं महाद्भुतं। चतुर्दशसहस्राणि तदा पञ्चशतानि च भविष्यं परिसङ्ख्यातं मुनिभिस्तत्त्वदर्शिभिः। अष्टादशसाहस्रं वै पुण्यं भागवतं किल तदा चायुधसङ्ख्याकं पुराणं ब्रह्म सञ्जगम्। द्वादशैव सहस्राणि ब्रह्माण्डं च शताधिकं तदाष्टादशसाहस्रं ब्रह्म वैवर्तमेव च। अयुधं वामनाख्यं च वायव्यं षष्टदानि च चतुर्विंशतिसङ्ख्यातः सहस्राणि तु शौनक। त्रयोविंशतिसाहस्रं वैष्णवं परमाद्भुतं चतुर्विंशतिसाहस्रं वाराहं परमाद्भुतं। षोडशैव सहस्राणि पुराणं चाग्निसंहितं पञ्चविंशतिसाहस्रं नारदं परमं मतं। पञ्चपञ्चाशत्सहस्रं पात्माख्यं विपुलं मतम्। एकादशसहस्राणि लिङ्गाख्यं चादिविस्तृतम्। एकोनविंशत्साहस्रं गारुडं हरिभाषितं सप्तदशसहस्रं च पुराणं कूर्मभाषितम्। एकाशीतिसहस्राणि स्कन्दाख्यं परमाद्भुतं पुराणाख्या च संख्या च विस्तरेण मया नकाः। तदैवोपपुराणानि शृण्वन्तु ऋषिसत्तमाः सनल्कुमारं प्रथमं नारसिंहं ततः परं नारदीयं शिवं चैव दौर्वाससमनुत्तमं कापिलं मानवं चैव तदा चौषसनं स्मृतं वारुणं कालिकाख्यं च साम्बं नन्दिकृतं शुभं सौरं पाराशरप्रोक्तम् आदित्यं चादिविस्तरं माहेश्वरम् अभागवतं वासिष्ठं च सविस्तरम्। एतान्युपपुराणानि कथितानि महात्मभिः। अष्टादशपुराणानि कृत्वा सत्यवतीसुतः भारताख्यानमूलं चक्रे तदुपबृंहितं। मन्वन्तरेषु सर्वेषु द्वापरे युगे प्रादुकरोति धर्मार्थी पुराणानि यथाविधि। द्वापरे विष्णुर्व्यासरूपेण सर्वदा वेदमेकं च बहुधा कुरुते हितकाम्यया। अल्पायुषो लब्धबुद्धिं च विप्राज्ञात्वा कलावथ पुराणसंहितां पुण्यां कुरुते सौ युगे युगे। स्त्रीशूद्रद्विजबन्धूनां न वेदश्रवणं मदं तेषामेव हितार्थय पुराणानि कृतानि च। मन्वन्तरे सप्तमे शुभे वैवस्वदाभिधे अष्टाविंशतिमे प्राप्ते द्वापरे मुनिसत्तमाः व्याससत्यवती सूनुः गुरुर्मे धर्मवित्तमः। एकोनत्रिंशत् प्रभा सम्प्राप्ते द्रौणीर्व्यासो भविष्यति अधीतास्तु तदा व्यासाः सप्तविंशतिरेव च पुराणसंहिता तैस्तु कथितास्तु युगे युगे। ऋषय ऊचुः ब्रूहि सूत महाभाग व्यासा पूर्वयुगोद्भवाः वक्तारस्तु पुराणानां द्वापरे युगे। सूत उवाच द्वापरे प्रथमे व्यस्ताः स्वयं वेदा स्वयं भुवा प्रजापतिर्द्वितीये तु द्वापरे व्यासकार्यकृत् तृतीये चोचना व्यास चतुर्थे तु बृहस्पतिः पञ्चमे सविता व्यासः षष्ठे मृत्युस्तु द्वापरे मखवा सप्तमे प्राप्ते वसिष्ठस्त्वष्टमे स्मृतः सारस्वस्तु नवमे त्रिधामा दशमे तदा। एकादशे त्रिविश्रो भरद्वाजस्ततः परं त्रयोदशे चान्दरीक्षो धर्मश्चाभिश्चतुर्दशे त्रय्यारुणि पञ्चदशे षोडशे तु धनञ्जयः मेधातिथि सप्तदशे व्रतीह्यष्टादशे तदा।
अत्रिरेको न विंशेथ गौतमस्तु ततः परम् उत्तमश्चैयविंशेथ पर्यात्मा परिकीर्तदः वेनो वाजश्रवाश्चैव सोमायुष्याणमस्तदा तृणबिन्दुस्तदा व्यासो भार्गवस्तु ततः परम् तदशक्तिर्जादुकर्ण्यः कृष्णद्वैपायनस्तदः अष्टाविंशतिसङ्ख्येयं तदिदामा या मया श्रुता कृष्णद्वैपायनात् प्रोक्तं पुराणं च यथा श्रुतं श्रीमद्भागवतं पुण्यं सर्वदुःखौकनाशनं कामदं मोक्षदं चैव वेदार्थपरिबृंहितं सर्वागमरसारामं मुमुक्षूणां सदा प्रियं व्यासेन कृत्वादिशुभं पुराणं शुगाय पुत्राय महात्मने यद् वैराग्ययुक्ताय च पाठितं वै विज्ञानचैवारणिसम्भवाय श्रुतं मया तत्र रता गृहीतं यदार्थवद्व्यासमुखा मुनीन्द्राका पुराणगुह्यं सकलं समेदं गुरुप्रासादात् करुणानिधेश्च सुतेन पृष्टः सकलं जगाद द्वैपायनस्तत्र पुराणगुह्यम् अयो निजाद्भुतबुद्धिना वै श्रुतं मया तत्र महाप्रभावं श्रीमद्भागवतराङ्क्रीफलस्वादाहरसत्तमः संसारार्णवदुर्विहास्य सलिलं सन्दर्तुकामशुकः नानाख्यानरसायनं श्रुतिपुडै प्राम्नो शृणोद्बुधं तच्छ्रुत्वा न विमुच्यते कलिभयादेवं विदकक्षितौ पापीयानभिवेदधर्म रहितस्वाचारहीनाशयो व्याजेनाभिशृणोति यः परमिदं श्रीमत्पुराणोत्तमं भुक्त्वा भोगकलापमत्र विपुलं देहावसाने चलं योगी प्राप्यम् अवाप्नुयात् भगवती नामाङ्कितं सुन्दरं या निर्गुणा हरिहरादिभ्यप्यलभ्या विद्या सदां प्रियतमाद समाधिगम्या सा तस्य चित्तकुहरे प्रकरोभिद्भावम् यसं शृणोति सततं तु सती पुराणं सम्प्राप्य मानुषभवं सकलाङ्गयुक्तं पोतं भवार्णवजलोतरणाय कामं सम्प्राप्य वाजकमहो न शृणोति मूढो सौवञ्चितोऽत्र विधिना सुखदं पुराणं यः प्राप्य कर्णयुगलं पडुमानुषत्वे रागी शृणोति सततं च परापवादन् सर्वार्थदं सरसनिधिं विमलं पुराणं नष्टः कुतो न शृणुते भुवि मन्दबुद्धिः इति श्रीमद्भागवते प्रथमस्कन्धे तृतीयोऽध्यायः सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। थैंक यू।